व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अन्याः साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। अद्य सायं चिरं प्राण्हे प्रगेभ्यश्चिट्युलौ तुट्च इति सूत्रस्य विभाषा पूर्वाह्ना पराह्नाभ्याम् इति सूत्रस्य तत्र जातः इति सूत्रस्य स्रविष्ठा फाल्गुन्यनुराधा स्वातितिष्य पुनरवसुहस्त विशाखा षाढा बहुलाल्लुक इति सूत्रस्य च व्याख्यानं भवति। पूर्वं काशिका दृष्ट्या सायं चिरं प्राणे सायं चिरं प्राणे प्रगेभ्यश्चिट्युलौ तुट्च इति सूत्रस्य काशिका दृष्टा पूर्वं व्याख्यानं भवति। एतस्मिन् विषये काशिकाकारः कथयति यत् सायं प्रभृतिभ्यः शब्देभ्यः यौ ट्युलौ इति प्रत्ययौ भवतः तर्हि कस्मिन् विषये तदा उच्यते कालात् इत्येव, कालविषये एव। यतोहि इतः पूर्वम् अत्र यानि सूत्राणि सन्ति ततः पूर्वं कालाट्ठञ् इति सूत्रं वर्तते। अतः कालाट्ठञ् इत्यस्य अन्येषु सूत्रेषु अनुवर्तनं भवति। तेन श्राद्धे शारदः विभाषारोगातपयोः निशाप्रदोषाभ्यां च श्वसस्तुट्च सन्धिवेलादिनक्षत्रेभ्यो अण् प्राविश एण्याः वर्षाभ्यष्ट छन्दसि ठञ् वसन्ताच्च हेमन्ताच्च सर्वत्राण च तलोपश्च एतानि सर्वाणि सूत्राणि कालविषये एव कार्यं कुर्वन्ति। तथैव सायं चिरम् इत्यपि सूत्रं वर्तते, एतपि सूत्रं तथैव करोति। एवं विभाषा पूर्वाह्ना पराह्नाभ्याम् इति सूत्रम् अग्रे भवति। तो अत्र विभाषा पूर्वाह्ना पराह्नाभ्याम् इति यावत् काल इत्यस्य कालात् इत्यस्य अत्र अनुवृत्तिः सर्वत्र भवति। अनन्तरम् अग्रे तत्र जातः इति सूत्रं वर्तते, तत्र कालात् इत्यस्य वृत्तिः भवति इति एवं रूपेण तात्पर्यमस्ति। अतएव अत्र उच्यते काशिकाकारेण कालात् इत्येव, अर्थात् सायं चिरं प्राणे प्रगे अव्ययेभ्यः एतेभ्यः सर्वेभ्यः शब्देभ्यः कालविषये एव ट्यु इति प्रत्ययः ट्युल इति प्रत्ययः एतौ प्रत्ययौ भवतः तयोश्च आदिष्टयोः तुडागमः भवति। तयोश्च आदिष्टयोः, आदिष्टयोः इत्युक्ते यु इति स्थाने यदा अन् इति आदेशः तदा तुडागमः भवति। अतएव आदिष्टयोः इति उक्तं वर्तते। यदा अत्र सायन्तनं तो सायं भवः इति विग्रहे सायं भवः सायंकाले भवः। अत्र सायम् इति शब्दात् अनेन सूत्रेण यदा ट्यु इति प्रत्ययः भवति सायं ट्यु इति भवति। प्रकारस्य इति संज्ञायां जातायां तु लोपे लोपे कृत्यते यु इत्यस्थाने युवोर्डाव् इति सूत्रेण अन इति आदेशे सायम् अन इत्यवस्थायाम् अनेन तुडागमे सायन्तन इति भवति। अत्र प्रश्नः भवति संयोगशिष्टत्वात्
यदा ट्यू इति प्रत्ययः तदैव तुडागमः कथं न क्रियते तदा उच्यते यदा तुडागमः स्यात् तर्हि अत्र यदागमाः तद्गुणीभूता तद्ग्रहणेन गृह्यन्ते इति रीत्या यु इत्यनेन त्यू इत्यस्य ग्रहणं स्यात् सम्पूर्णस्य त्यू स्थान इति अनादेशः स्यात् तर्हि सायमनम् इति रूपप्रयोगः स्यात् सायन्तनम् इति रूपं न स्यात् इति कृत्वा अत्र तयोश्चादिष्टयोः तुडागमः भवति इत्युक्तं तत्र काशिकाकारेण वृत्तम् एवमेव चिरन्तनं प्राण्हेतनम् इति सिद्ध्यति प्राण्हे प्रगे इति एतौ तत्र द्वौ अपि अव्यशब्दौ एकारान्तौ भवतः इति कृत्वा अत्र प्राण्हेतनं प्रागेतरम् इति भवति अव्यय इत्यनेन दोषात् दिवा एतेषां ग्रहणं वर्तते तेन दोषातनं दिवातनम् इति भवति सायम् इति मकारान्तं पदम् अव्ययं वर्तते ततः अव्यत्वादेव अत्र प्रत्ययः सिद्धः पुनः अत्र सायम् इत्यस्य पृथक् ग्रहणं किमर्थम् इति प्रश्नः भवति सायम् इति मकारान्तं पदम् अव्ययम् तथा अव्यत्वादेव सिद्धः प्रत्ययः यस्तु स्यतेः अंतकर्मणः घञ् साय शब्दात् तस्येद मकारान्तत्वं प्रत्ययसंयोगे निपात्यते तेन उच्यते अत्र किमस्ति स्यति अंधकारम् इति सायम् एवम् अत्र सायं शब्दः अत्र घञ् प्रत्ययान्तः साय इति शब्दः तस्य इदं मकारान्तत्वम् अत्र प्रत्ययसंयोगेन निपात्यते अर्थात् साय इति शब्दात् मकारान्तत्वं ट्यू इति प्रत्ययः अथवा ट्युल् इति प्रत्ययः अत्र उच्यते अनन्तरं सायं यु इत्यवस्थायां यु इत्यस्य अनादेशे तुडागमे च सायन्तरम् इति रूपं भवति अतः अत्र सायन्तरम् इति शब्दः यः वर्तते तत्र सायम् इति शब्दः घञ् तत्र शीयवन्धने इति धातोः अत्र अथवा शो अंतकर्मणि इति धातोः अत्र तत्र घञ् प्रत्यये कृते साय इति शब्दः भवति अत्र प्रत्ययेन सहैव अत्र मकारान्तत्वस्य निपातनं भवति इति काशिकाकारस्य आशयः दिवसावसानं सायः दिवसावसानं सायः इति तत्र तो श्रोतनुकरणे इत्यतः स्यति दिवसम् इति सायः इति भवति एवं चिरशब्दस्य मकारान्तत्वं निपात्यते प्राणे प्रगे इति एकारान्तत्वम् एव गृह्यते तो एवं चिरपरुत्परारित्नेभ्यो चिरपरुपरारिभ्यस्त्नो वक्तव्यः इत्यपि उच्यते इति वार्तिकमस्ति चिरशब्दात् परुशब्दात् चिरशब्दात् परुतशब्दात् परारिशब्दात् अत्र न प्रत्ययः भवति तदेन चिरत्नं परुत्नं परारित्नम् इति प्रयोगः भवन्ति अग्रे तावत् वार्तिकं भवति प्रगस्य छन्दसि गलोपश्च प्रग इति शब्दात् छन्दसि तत्र न प्रत्ययः गकारस्य लोपः भवति प्रत्नम् इति रूपं भवति अग्र पश्चात् डिमच् अग्रशब्दात् तत्र पश्च शब्दात् डिमच् प्रत्ययः पश्चात् शब्दात् अग्रशब्दात् पश्चात् शब्दात् डिमच् प्रत्ययः अत्र टी लोपे कृते सति अत्र अग्रिमं पश्चिमम् इति भवति अन्ताच्चेति वक्तव्यम् अन्तशब्दादपि डिमच् प्रत्ययः भवतेन अन्ते भवम् अन्तिमम् इत्यपि रूपं सिद्ध्यति तो एवं काशिकाकारेण एतत् सूत्रस्य सम्यक्तया व्याख्या कृता वर्तते अधुना भाष्यदृष्ट्या वयं विचारयामः भाष्यकारः अत्र प्रथमं तत्र स्वकीयं वाक्यमेव पठति चिर परुत् परारिभ्यस्त्नो वक्तव्यः इति भाष्यवार्तिकम् एतत् वर्तते कारण तत्र बरुरुचिवार्तिकं नास्ति चिरशब्दात् परुतशब्दात् परारिशब्दात् त्न प्रत्ययः भवति तेन चिरत्नं परुत्नं परारित्नम् इति भवति प्रगस्य छन्दसि गलोपश्च नश्च वक्तव्यः प्रगशब्दस्यापि तत्र त्न प्रत्ययः भवति गकारस्य लोपः भवति तेन प्रत्नम् आत्मान इति रूपं जायते
एवं तत्र अग्रादि पश्चात डिमच स्मृता। अग्र शब्दात आदि शब्दात पश्चिम पश्चात शब्दात डिमच प्रत्यय भवति। तेन अग्रिमम आदिमम पश्चिमम एतानि रूपाणि भवन्ति। अन्ताच्चेति वक्तव्यम्, अन्तःशब्दात् भवति। एवं एतेषां विषये अत्र उक्तम्। अत्र एकः विषयः अत्र ध्यातव्यः वर्तते। अत्र अग्रादि पश्चात् डिमच स्मृतः इति एव रूपेण भाष्यकारः एतद् वार्तिकम् अत्र पठितवान्, किन्तु अग्र पश्चात् डिमच इत्येव स्वीकृतवान् काशिकाकारः। तत्र आदिशब्दस्य त्यागं कृतवान्। मन्ये तत्र आदिशब्दः अपि पठितव्यः, किन्तु रभसा अत्र त्यक्तः वर्तते, अथवा अग्रे तत्र विचारः भवति। तत्र अत्र प्रश्नः भवति यत् यदत्न इति प्रत्ययः भवति अग्रादि पश्चादि इत्यादि शब्देभ्यः, तर्हि टिट्टिलौ प्रत्ययौ भवतः न वा? किमत्र करणीयम्? एतद् विषये अत्र प्रदीपकारः कथयति, टिट्टिलाभ्यां नस्य समावेशः इष्यते न तु ट्युट्युलोर्बाधः इत्याहुः। अर्थात् न प्रत्ययः भवति, ट्युट्युल् एतौ प्रत्ययौ भवतः इत्याहुः इत्युक्तम्। एतस्मिन् विषये अत्र नागेशभट्टः कथयति, आहु इत्याहुरिति तत्र प्रतीकमादाय सः कथयति, अत्र अरुचिबीजं तु परुत् परारिभ्यां समावेशे मानाभावः। अर्थात पश्चिमम इति तु तत्र पश्चिमम इति तु रूपं भवति, न क्षम्यतां, तत्र चिर इति रूपं भवति, चिरत्नम। किन्तु परुत् एवं परारि इति शब्दयोः अत्र यः समावेशः, तस्मिन् विषये कश्चन तत्र किमपि प्रमाणं नास्ति। एतद् विषये अर्थात् तत्र न प्रत्ययः केवलं तत्र चिर शब्दात् परुत् शब्दात् परारि शब्दात् तु भवति। यतोहि चिर शब्दस्य साञ्चिरम् इत्यत्र पाठः, तेन ट्युट्युल् इति प्रत्ययः भवति, तेन चिरन्तनम् इति प्रयोगः जायते। किन्तु परारि शब्दात् परुत् शब्दात् टिट्युलौ भवतः एतस्य कथनं न तु भाष्ये न तु अन्यत्र वर्तते। अतः अत्र टिट्युलोर् न तु टिट्युलोर्बाधः इति कथनं यत् प्रदीपकारस्य वर्तते, तस्मिन् विषये किमपि प्रमाणं नास्ति इति तत्र आशयः वर्तते नागेशभट्टस्य। एतस्मिन् विषये किमपि तथा कथनीयं तु नास्ति, यतोहि तत्र मानाभावः किं नाम न तु भाष्यकारस्य प्रमाणं वर्तते, न च तत्र वार्तिकारस्य प्रमाणं वर्तते, न च अत्र सूत्रकारस्य प्रमाणं वर्तते। किन्तु कैयटः अत्र एवं रूपेण अत्र वदति यत् टिट्युलाभ्यां नस्य समावेशः इष्यते न तु टिट्युलोर्बाधः इत्याहुः। अनेन तत्र परुत्तनं परारितनम् इत्यपि भवति रूपं। तत्र मानभाव नाम एतेषां तथा प्रयोगः कुत्रापि स्यात्। प्रयोगश्चेन्नास्ति तर्हि प्रमाणाभावः। नागेशभट्टस्य कथनं वर्तते, एतेषां प्रयोगाणां तत्र सिद्धिर्तु भवितुमर्हति, किन्तु प्रयोगाभावात् अत्र यतोहि कुत्रापि एतेषां तत्र परुत्तनं परारितनम् इति प्रयोगः कुत्रापि न लभ्यते इति कृत्वा अत्र मानभावः इत्यस्य आशयः। अग्रे तावत् प्रश्नः भवति, अथ सायचिरयोः किं निपात्यते? अत्र साय शब्दे चिर शब्दे किं निपात्यते? अत्र वार्तिककारः कथयति, सायचिरयोः मकारान्तत्वं प्रत्ययसन्नियुक्तम्। अर्थात सायं चिरयोः मकारान्तत्वं प्रत्ययसंनियोगेन निपात्यते।
अर्थात तत्र साये भवः चिरे भवः अत्र चिरे भवः साय भवः इति तात्पर्यं वर्तते। यथा अत्र पूर्वम् उक्तमासीत् तत्र शीय तनुकरणे इति धातोः अत्र घञ् प्रत्ययः साय शब्दः, चिर शब्दः एवमपि तथैव भवति। अत्र चीय चयने धातोः रक् प्रत्यये कृते अपि तत्र चिर इति शब्दः निष्पद्यते। तत्र चीयते अपचीयते कालः इति चिरम्, चीयते अपचीयते कालः इति चिरम्। यत्र कालस्य अपचयः भवति तत्र भवति। एवम् एतस्य शब्दस्य आशयः अत्र चयने धातोः रक् प्रत्यये कृते शब्दे चिर इति शब्दः निष्पद्यते। तो चिरे भवः साये भवः श्यति स्यति तनु करोति दिवसम् इति सायम् इति सायः अथवा एवं कालः सायः कालः। तत्र साय शब्दः चिर शब्दः अतः तत्र भवः इति विग्रहे अत्र सायं चिरम् इति सूत्रेण मकारान्तत्वं प्रत्ययसंनियोगशिष्टं नकार तत्र मकारान्तत्वं तथा साये भवः सायन्तनं चिरे भवः चिरन्तनम् इति विग्रहकार्यं करणीयः इति भाष्यकारस्य आशयः। अतएव अत्र सायचिरो मकारान्तत्वं प्रत्ययसंनियोगे निपात्यते सायन्तनं चिरन्तनम् इत्युक्तवान् भाष्यकारः। उच्यते नैतदस्ति प्रयोजनम्। अत्र एतस्य मकारान्तनिपातनस्य आवश्यकता नास्ति। यतोहि मकारान्तः एव सायं शब्दः अव्ययगणे पठितः वर्तते, तेनैव तस्य ग्रहणं स्यात्। अतिरिक्ततया मकारान्तनिपातनस्य का आवश्यकता इति प्रश्नः। अत्र विषये नागेश तत्र कैयटः अपि कथयति यत् अनेन साय शब्दः प्रत्याख्यायते, अनेन सायं शब्दः प्रत्याख्यायते अव्ययत्वादेव ठिक्टिलोः सिद्धत्वात्। यतोहि सायम् इति शब्दः अव्ययः मकारान्तः पठितः, चिरम् इति शब्दः मकारान्तः पठितः। अत्र अनयोः शब्दयोः तत्र पृथक्तया कथन तत्र उपदेशस्य आवश्यकता नास्ति, अतः अनयोः प्रत्याख्यानं भवति। एवं रूपेण अत्र उच्यते तत् अनेन सायं शब्दः प्रत्याख्यायते अभ्यस् तत्र अव्ययत्वादेव ठिक्टिलोः सिद्धत्वात्। चिरशब्दैः तु मान्तत्वं निपात्यते। साय शब्दस्तु घयन्तः अवसानमात्रवाची न तु कालविशेषवाची। साय शब्दः अवसानवाची वर्तते किन्तु कालविशेषवाची नास्ति। तस्य इह ग्रहणम् अयुक्तम् इति भाष्यपङ्क्तेः आशयः इति कैयटः वदति। अत्र केचित्तु इति इत्यनेन विषये अत्र कैयटः यत् उक्तवान् तद्विषये नागेशः अपि कथयति। न च साय शब्दस्यापि लक्षणया कालविशेषपरत्वे कालाठ्य निवारणाय सूत्रे तद्ग्रहणम् इति प्रश्नः उत्थापितः। साय शब्दः भवतु नाम अवसानवाची वर्तते किन्तु दिवसावसानवाचित्वात् अत्र लक्षणया कालवाची भवति। तो कालविशेष बोधकत्वेन अत्र कालाठ्य इति ठञ् प्रत्ययः न भवेत् इति कृत्वा अत्र साय इति शब्दः सायं चिर इति सूत्रे ट्यूट्यूल् प्रत्यययोः विधानाय कथितः वर्तते इति वक्तुं शक्यते। इति विषये तत्र नागेशः समाधाति अनभिधानेन तत्र तदभावकल्पनात् इत्याशयः। अर्थात् तथा अभिधानं नास्ति कुत्रापि तस्य तादृशप्रयोगः नास्ति इति कृत्वा तत्र एतस्य अभावः इति कथितः वर्तते तत्र कैयटेन। एतद्विषये केचित् इत्यादिना पुनः नागेशः कथयति अकारान्त साय शब्दस्य घयन्तस्य अनभिधानमेव इति भाष्याशयः। अतएव अग्रे प्रश्नः कथं सायाह्नः इत्यादि अन्यथा अवसान वचनस्य तस्थकाललक्षणया सायाह्नः इत्येतेषु समासोपपत्तौ प्रश्नासङ्गतिः स्पष्टैव याहुः। केचित् इत्यादिना तत्र भाष्यस्य आशयं प्रकटयति यत् साय शब्दः यः वर्तते तत्र सः नास्ति नैतस्य सायं मकारान्तः यः सायं शब्दः
प्रयुक्तः वर्तते अव्ययी भावे तस्यैव ग्रहणं वर्तते। अतः सायम् इत्यत्र मकारान्तत्वं ग्राह्यं मकारान्तस्य विपातनं भवति तदर्थम् अत्र न भवति। यदि मकारान्तः तर्हि कथं सायाह्नः सायाह्न इति शब्दः कथं सिद्ध्यति? तदा उच्यते सायमोह्ने मलोपश्च सायमोह्ने मलोपः वक्तव्यः। अर्थात यदा साय इति शब्दः अन्य विषयवाचकः भवति अन्नावसान विषयवाचकः भवति तदा अन्य शब्दे परे अत्र मकारस्य लोप सायमिति सायमः अन्ये मलोपश्च इति वक्तव्यः। अर्थात सायं शब्दस्य अन्ये शब्दे परे शब्द मकारस्य लोपः भवति अन्ये शब्दे परे इति अत्र सायाह्नः इत्यत्र मकारस्य लोपः सायाह्नः भवति। कथं सायतरे अत्र सायतरे इति कथं भवति? तरे चेति वक्तव्यम्। अर्थात तरे इति शब्दे परेपि मकारस्य लोपः भवति इत्यपि वक्तव्यम्। कथं सायं साये सायं साये इति कथं भवति? तदा उच्यते वासप्तम्याम् इति वक्तव्यम्। अर्थात सप्तमी विभक्ति परे तत्र मकारस्य वैकल्पिकः लोपः भवति। तेन कदाचित् तत्र साय इति भवति मलोपे कृते साय इति भाष्यकार वचन प्रामाण्यात् अव्ययसंज्ञा भावः अत्र अव्ययसंज्ञा भवति। एतद् विषये अत्रोच्यते तत्र प्रदीपकारेण अन्नोन्न एतेभ्य इत्यन्नादेशः टजन्तः निर्दिष्टः वर्तते। संख्या विषय पूर्वस्यान्नस् इति ज्ञापकात् एकदेशी समासत्र भवति। सायतरः इत्यत्र तरप् प्रत्ययः भवति तर्हि तरप् ए रूपमेतत्। वासप्तमिति मलोपे च कृते साई इति भाष्यकार वचन प्रामाण्यत अव्ययसंज्ञा भावत्र अव्ययसंज्ञा भवति तथा मकार लोपे कृते सप्तमी एकवचने साई इति रूपं जायते। इत्थं भगवता तत्र भाष्यकारेण व्यागत तस्य आशयः। अग्रे तावत् सायमण्डन मभित्वरयन्त्यः इति प्रयोगः कुत्रापि मिलति। तत्र सायमण्डन इत्यत्र साय इति शब्दस्य यः पाठः स चिन्तनीयः इति तत्र नागेशभट्टः कथयति। चिरम् इति अव्ययनैव सिद्धे चिरशब्दाच्च नैनैव ठञः बाधे सिद्धे तदुत्पादनात् चिरम् इति अव्ययम् अप्रामाणिकम् इत्यपि कथयति। तथा चिरम् इति अव्ययः नास्ति अव्ययपदं नास्ति तत्र अप्रामाणिकपाठः इति भाष्यकथनात् तत्र सूच्यते। एवं रूपेण अत्र प्रतिपादितम्। अग्रे तावत् विचारः भवति। यद्यपि अत्र एवमपि विचारणीयं वर्तते। सायम् इति शब्दः चिरम् इति शब्दः अव्यये यद्यपि पठ्यते तथापि अत्र सायं चिरं प्राणे प्रयभ्यस्तिलो तुश्च इति इत्यत्र यः सायम् इति चिरम् इति पाठः स्वीकृतः तेन इत्थं वक्तुं शक्यते यत् तत्र तक्रकौण्डिन्यन्यायेन अत्र सायं चिरम् इत्यस्य पाठस्य अत्र अनयोः पाठस्य अत्र सत्त्वात् अत्र इत्थं वक्तुं शक्यते यत् अव्ययत्वेन तेषां ग्रहणं तत्र न भवति टिट्युल इति प्रत्यययोः कर्तव्ये। यदा इत्थं क्रियते तदापि कश्चन दोषः न भवति अत्र तथा विचारस्य आवश्यकता तथा न भवति इत्यपि वक्तुं शक्यते। यतोहि यथा अत्र सर्वे ब्राह्मणो दधिदीयतां तक्रं कौण्डिन्याय तो सत्य तत्र दधिदानस्य तत्र दाने कार्येपि तक्रदानस्य संभवात् तथापि तक्रदाने दानेन दधिदानं निषिध्यते। तथैव अत्रापि यद्यपि अव्ययादेव सायं शब्दात् चिरम् इति शब्दात् तत्र स्यात् ट्युटुल प्रत्ययो तत्र भवेतां तथापि सायं चिरम् इति पृथक् पाठनात्
अव्ययत्वेन एतेषां क्वचित् ग्रहणं न भवति इति कल्पनात् अत्र साङ्ख्यवेद शब्दस्य पाठः चरितार्थः भवति इत्यपि कल्पयितुं शक्यते। एवं रूपेण कश्चन विचारः स्मदीयः भवति। यद्यपि तस्मिन् विषये तत्र ये आचार्याः विद्वांसः सन्ति ते प्रमाणत्वेन अत्र भवितुमर्हन्ति इति मम आशयः इति वक्तुं शक्यते। अथ प्राणिनः प्रगयोः किं निपात्यते, अत्रापि प्रश्नः वर्तते। प्राण्यः प्रगयोः एतदन्तत्वं, प्राणप्रगयोः एकारान्तत्वं निपात्यते। प्राण्यः तनं प्रगेतनम् इति तत्र उच्यते नैतदस्ति प्रयोजनं सप्तम्या अलुकापि सिद्ध। अत्र सप्तमी विभक्ति तस्य अलुक् भवति इति वक्तुं शक्यते। अत्र निपातनस्य आवश्यकता नास्ति। तदा उच्यते भवेत् सिद्धं यदा सप्तमी भवति तदा तु इत्थं भवितुमर्हति। यदा तु अन्याः विभक्तयः सन्ति, यदा प्रथमा भवतु द्वितीया भवतु तदा किं स्यात्, तदा न सिद्ध्यति, तदा तत्र प्रयोगः न भवितुमर्हति। उच्यते अत्र तुट्युक्तं तुट्यादेशानुपपत्तिः अनादित्वादिति। तुटि कृते आनदित्वाभावात् आदेशः न प्राप्नोति। अत्र एवमस्ति तुट्युक्तम्। अत्र उच्यते यदा ट्यु इति प्रत्ययः, ट्युल् इति प्रत्ययः, अत्रैव तुडागमः साध्यः, तर्हि अत्र किं भवति, यु इत्यस्य अनादेशः कथं भवितुमर्हति। यत् अंगसंज्ञानिमित्तः यु इत्यस्य स्थाने अनादेशः, तत्र उच्यमानः यु इति शब्दः तुटि कृते तत्र तथा तत्र तस्य स्वरूपं त्यु इति स्यात्। त्यु शब्दः अंगनिमित्तं स्यात्, न तु यु इति शब्दः तत्र अंगनिमित्तः। तर्हि त्यु इत्यस्थाने अनादेशः स्यात्, केवलम् ईकारस्य न स्यात्, किन्तु योर्नाग् इत्यत्र यु इत्यस्य ग्रहणं, तर्हि यु इत्यस्य ग्रहणैव न स्यात्। अतएव तुटि कृते अनादित्वात् आदेशः न प्राप्नोति इति प्रश्नः। तदा उच्यते तर्हि तुट् इत्यस्थाने तुक् इति क्रियते। एवं तर्हि पूर्वान्तः करिष्यते। तदा उच्यते पूर्वान्ते विसर्जनीयः। यदि पूर्वान्तः विसर्जनीयः वक्तव्यः, प्रातस्तनं पुनस्तनम्। अत्र प्रातर् इति शब्दः, पुनर् इति शब्दः, तस्य विसर्गे सकारादेशे प्रातस्तनं पुनस्तनं प्रातर्तनं पुनर्तरम् इति रूपं स्यात्। परादौ पुनः सति खर्वसानयोर्विसर्जनीयः इति विसर्जनीयः सिद्धः भवति। तत्र सकारः प्रातः तनं पुनः तनम् इति स्यात्। एवं रूपेण कश्चन दोषः आपतति। तदा उच्यते अस्तु तर्हि परादिः एव करणीयः। किन्तु परादिः यदा क्रियते स एव दोषः। तुटि कृते अनादित्वात् तत्र आदेशः न प्राप्नोति। उच्यते सिद्धं तु आदिष्टस्य तुट् वचनात्। अत्र सिद्धम्, अत्र तत्र तुडागमः भवति तुट् च। तर्हि यतो हि प्रयोगस्थं स्वरूपम् अन् इति भवति। अतः अनित्यस्य प्रयोगस्य स्वरूपस्य सत्त्वात् अत्र आदिष्टं यत् अन् इति रूपं तस्यैव तुडागमः भवति। सिद्धं तु आदिष्टस्य तुट् वचनात् इति कथनस्य आशयः। कथम् आदिष्टस्य तुट् वचनात् इति? तुड् आदिष्टस्य इति वक्तव्यम्। तुड् आदिष्टस्य इति वक्तव्यं। तर्हि यदा भवान् कथयति आदिष्टस्य तुड् वचनात्, तर्हि यतो हि तत्र उल्लेखस्तु नास्ति सूत्रे। सूत्रे तु सायं चिरं प्राणे प्रगेभ्यो श्लोश्लो तुट् च इत्येव। तुट्युलौ आदिष्टस्य तुट् च इति स्यात् सूत्रं। तो आदिष्टस्य तुट् या तुडादिष्टस्य इति स्यात्। तुट् च तुडादित्यस्य च इति तत्र सूत्रे पाठः तथा करणीयः भवेत्। तर्हि प्रश्नः भवति तुडादिष्टस्य च इति वक्तव्यं वा न वा वक्तव्यं?
तत्तर्हि वक्तव्यं भाष्यकारः कथयति न वक्तव्यं कथं संनियोगात् वा अथवा चेन संनियोगः करिष्यते चकार तुट् च इति भवति तो चकारेण अत्र अनुक्तं समुच्चयते अनुक्तं किम् आदिष्टस्य तो अत्र अथवा चेन संनियोगः करिष्यते तुर्च किंच यच्चान्यत् प्राप्नोति किंचान्यत् प्रति आदेशः तो चकार यत् अन्यत् प्राप्नोति तस्य तुडागम एवं रूपेण चकारेण तस्य सर्वस्य ग्रहणम् अत्र कर्तुं शक्यते तो इत्थम् अत्र एतस्य सूत्रस्य व्याख्याने यत् समागतं तत्र सायमिति शब्दः तत्र न पठनीयः अव्ययेभ्यः एव तत्र कार्यं स्यात् एवं तत्र परादि शब्दः परशब्दः तत्र परुतशब्दः परारि शब्दः यः वर्तते तस्य विषये तथा न करणीयम् एवं रूपेण अत्र अनेके विचाराः अत्र समागताः येषां समाधानमत्र विहितं कुत्रचित् प्रयोगाभावः तत्र परारितनम् एवं तत्र किं नाम तत्र परुत्तनम् इति रूपौ इति प्रयोगौ न भवतः इति कृत्वा मानाभावात् अत्र ट्युल इति प्रत्ययो न भवतः इत्यपि चिन्तितं सायं शब्दस्य यथा पाठः वर्तते चिरमिति शब्दस्य पाठः वर्तते तस्मिन् विषये अत्र मकारान्तस्य निपातनमत्र न करणीयम् अविधि सायं चिरम् इति तत्र उभेपि पदे तत्र अव्यत्वेन ग्राह्ये अत्र चिर इति शब्दः तत्र मकारान्तः अत्र अव्यगिरणिपाठः नास्ति यथा चिरिति शब्दस्य पाठः तत्र स्वीकर्तुं शक्यते तत्र मकारस्य निपातने मकारान्तत्वं निपातनतो इत्यपि भाष्यकृत्या विचारो भवति किन्तु कश्चन ममाशयोऽपि अत्र प्रकटितः तत्रापि विचारः करणीयः अस्तु तावत् अग्रे सूत्रं वर्तते विभाषा पूर्वाण्यः पराणाभ्यां यथा पूर्वमस्माभिः उक्तमासीत् एतद् सूत्रं कालविषये प्रवर्तते तेन पूर्वाण्यशब्दात् पराण्यशब्दात् विकल्पेन ट्युल इति प्रत्ययो भवतः तुडागमो भवति तुडागमः पक्षे तावत् कालात् ठञ् इति ठञ् प्रत्ययः भवति अतः पूर्वाह्णे तनम् अपराह्णे तनम् इति प्रयोगो भवतः पक्षे कालात् ठञ् इति ठञ् प्रत्यये कृते सते पौर्वाह्णिकम् आपराह्णिकम् इति प्रयोगो भवतः घकालतनेषु कालान् इति सप्तम्या अलुक अत्र भवति तेन तत्र प्राण्हे तनं पूर्वाह्णे तनम् इति रूपं जायते यदा तु न सप्तमी समर्थ विभक्ति पूर्वाह्णः सोढः अस्य इति पूर्वाह्ण तनम् इति भवितव्यम् इति व्याख्यानं वर्तते काशिकाकारस्य एतद्विषये भाष्यकारः अपि तथैव व्याख्याति स कथयति पूर्वाह्णः पराह्णाभ्यां सुबन्तवचनं सप्तमी श्रवणात् अत्र पूर्वाह्णः पराह्णाभ्यां यत् सुबन्तवचनं वर्तते तर्हि सप्तमी श्रवणार्थं सप्तम्याः श्रवणं स्यात् पूर्वाह्ण पराह्णाभ्यां सुबन्तत्वं वक्तव्यं किं प्रयोजनं सप्तमी श्रवणात् सप्तम्याः श्रवणं यथा स्यात् पूर्वाह्णे तनं पराह्णे तनं तत्र प्रश्नः भवति तर्हि वक्तव्यं तत्र सुबन्तवचनं सप्तमी श्रवण इत्यादि रूपेण तत्र वचनमपि करणीयं वा स्यात् उच्यते न वक्तव्यं तर्हि कथं तत्र ज्ञानं स्यात् तदा उच्यते आचार्यप्रवृत्तिर्ज्ञापयति भवति यत्र सप्तमी इति यदयं घकालतनेषु कालनाम्ना इति सप्तम्याः अलुकं शास्ति अनेन ज्ञायते अत्र यद सप्तमी विभक्तिर्भवति तस्य अलुक जायते अलुक वचनं ज्ञापकम् इति चेत् अव्ययात् सप्तमी प्रसंग अलुक वचनं ज्ञापकम् इति चेत् अव्ययात् सप्तमी प्रसंग जैसा दोषातनं दीवातनम् अत्रापि सप्तमी विभक्ति स्यात् अस्तु अव्ययात् लुक भविष्य भवतु नाम अव्ययात् सप्तमी तो भवतुमर्हति किन्तु अव्ययादात् सुप इति सूत्रेण तस्य लुक भवतुमर्हति अतः कश्चन न दोषः तर्हि इहापि लुक प्राप्नोति पूर्वाह्णे तन अपराह्णे तनम् इति अत्र कथं लुक न भवति तदा उच्यते अलुगत्र लुकं बाधिष्यति अत्र घकालतनेषु कालनाम्नः इति सूत्रेण यत् सप्तम्याः अलुक भवति तेन लुकः प्रतिषेधः भवति अनेन अलुगत्र लुकं बाधिष्यते इहापि तर्हि बाधेत् दोषातनं दिवातनम् इति अत्र कथं न बाधा भवति उच्यते समानाश्रयः लुक अलुका बाध्यते
अलुका लुग् यद् बाध्यते तत्र समानाश्रयः लुक् समानाश्रयः लुक् अलुका बाध्यते। प्रश्नः भवति कश्च समानाश्रयः? तदा उच्यते यः प्रत्ययाश्रयः, यः प्रत्ययाश्रयः लुग् तत्र सः तत्र भवति। यथा यः प्रत्याशयः यत् अत्र च प्रागेव प्रत्योत्पत्ति लुग् भविष्यति। यतो यत्र तु तस्य प्रत्योत्पत्ते प्रागेव लुग् भवति न सिद्ध्यति। इहि सति प्रत्यये लुका भवितव्यं, सति लुकि अलुका भवितव्यं। तत्र च प्रत्यय एव नास्ति कुतो लुग् भविष्यति। यतो हि यदा विधानं भवति तदा तस्य प्रत्ययत्वं, यदा विधानमेव न स्यात् तस्य प्रत्ययत्वं कस्य स्यात्? यदा प्रत्ययसंज्ञा भवति तदा लुग् भवति। लुकि सति तत्र सति लुकि अलुका भवितव्यं। तत्र च प्रत्यय एव नास्ति कुतः लुग् भविष्यति इति प्रश्नः। तो सैषा ज्ञापकेन असति विभक्ति आकृष्यते। असति अविद्यमाना विभक्ति यत्र आकृष्यते तेन सा यथैव इह बाधिका भवति। तत्र संप्राप्ता ये विभक्ति तस्य लुकः बाधिका भवतेन पूर्वाण्येतनम् अपराण्येतनम् इहापि स्यात् दोषातानं दिवातनम् इत्रापि तथैव प्रयोगस्य स्थितिः स्यात्। तदा उच्यते एवं तर्हि न ब्रूमः लुग्वचनं ज्ञापकं भवति अत्र सप्तमी, अर्थात अलुग्वचनं ज्ञापकं भवति अत्र सप्तमी एवं न तर्हि किं तर्हि भवति सुबन्ताद् उत्पत्ति, सुबन्तात् तद्धितोत्पत्ति इति ज्ञायते। किं तर्हि ज्ञाप्यमेतत् यावता समर्थानां प्रथमादिति वर्तते सामर्थ्यं च सुबन्तेन। कथम् एतस्य ज्ञानं स्यात्? यथा उच्यते समर्थानां प्रथमाद् वा इति तत्र समर्थानाम् इत्यस्य अत्र अनुवृत्तिः भवति। यावता समर्थानां प्रथमात्, अत्र प्रथमात् इति वर्तते, तो सामर्थ्यं नाम किं? सामर्थ्यं च सुबन्तेन भवति, सुबन्तेन तो ज्ञाप्यम् इत्याह, अर्थात सुबन्तेन ज्ञाप्यं भवति सामर्थ्यं। कथं? ज्ञाप प्रातिपदिकात् इत्येव वर्तते, तत्र कुत एतत्ता सुबन्ताद् उत्पत्तिर्भविष्यति इति प्रश्नः जायते। यतो हि ज्ञाप प्रातिपदिकात् यस्य अधिकारः, तो अधिकारस्य सत्त्वात् अत्र तद्धित विषये प्रातिपदिकात् तद्धितोत्पत्ति इत्येव नियमः। कथं तर्हि सुबन्तात् तद्धितोत्पत्तिः भवान् कथयति इति प्रश्नः अत्र जायते। ज्ञाप प्रातिपदिकात् इति तत्र कुतः एतत् सुबन्तात् उत्पत्तिर्भविष्यति, न पुनः ज्ञाप प्रातिपदिकात् इति। तदा उच्यते कथं यत् तदुक्तं वृद्धा वृद्धवर्णस्वर द्यज लक्षणे च प्रत्ययविधौ तत् संप्रत्ययार्थम् इति। अत्र विचार्यते, तत्र द्योतकारः अत्र किञ्चित् विचार्यते। द्योतकारं विषये तत्र ज्ञात्वा अग्रे तत्र वयं तत्र विचारं कुर्मः। सुबन्तात् तद्धितोत्पत्ति इति विषये यद् भाष्यकारेण उक्तं तदा उच्यते स्वार्थ द्रव्य लिंग संख्याकारकैः परिपूर्णार्थस्य पदस्य पदान्तरेण सम्बन्धः। पदस्य पदान्तरेण सम्बन्धः कदा भवति? यदा स्वार्थस्य प्रवृत्तिः भवति। स्वार्थं नाम किं? स्वार्थ द्रव्य संख्याकारक एते सर्वे अपि अर्थाः सन्ति प्रातिपदिकस्य, तो तं सर्व तत्र तैः परिपूर्णः यः शब्दः तत् परिपूर्णार्थस्य पदस्य तत्र पदान्तरेण सह सम्बन्धः भवति इत्यर्थः ज्ञाप्यते इति। यावता समर्थानां प्रथमाद् वा इति किं पुनः समर्थम्? अर्थाविधाने यच्छक्तं कृतवर्णानुपूर्विकं पदं तादृशं तत्र सूत्रम् स्वरूपमत्र गृह्यते, तत्सूत्रभाष्योक्तिः इति ज्ञायते। कृतानुपूर्विकत्वं परं ज्ञाप्रतिपदिकांशे एव इत्यर्थः। तो कृतवर्णानुपूर्विकत्वं तत्र ज्ञाप्रतिपदिकांशे एव वर्तते, न पुनः ज्ञापिति। यत्सुपि सत्यर्थबोधे शक्तं ततः प्रथमा प्रातिपदिकात् इत्यर्थः भविष्यति इति भावः एव रूपेण नागेशभट्टः एतस्य व्याख्यानं कृतवान्। अग्रे तावत् भिन्नतया विचारः अत्र उपस्थितः। कथं यत्तदुक्तं वृद्धा वर्णस्वर द्यज लक्षणे च प्रत्ययविधौ तत्संप्रत्ययार्थम्। अर्थात् वृद्ध शब्दः भवतु, अवृद्ध शब्दः भवतु, अवर्ण भवतु,
स्वर भवतु द्वजलक्षणे च प्रत्ययविधौ वृद्धा वृद्ध वर्ण स्वर द्वजलक्षणे च प्रत्ययविधौ तत्संप्रत्ययार्थम् अत्रापि विचारः करणीयः। अत्र कैकेटः कथयति यदि अलुगविधानेन समर्थस्य प्रकृतित्वम् अनुमीयते तथा ज्ञाप्रातिपदिकारस्य वृद्धादि विशेषणत्वेन ज्ञाप्रातिपदिकस्य प्रकृतित्व प्रतिपादनं प्रयोजनं यद उक्तं तत् कथं न विरुध्यते इति प्रश्नः भवति कथम् इत्यादि इति प्रश्नः अत्र कैकेटेन उपस्थापितः। यदि अलुगविधानेन समर्थस्य प्रकृतित्वं मीयते तदा ज्ञाप्रातिपदिकाधिकारस्य वृद्धादि विशेषणत्वेन ज्ञाप्रातिपदिकस्य प्रकृतित्व प्रतिपादनं प्रयोजनं यद्वर्तते तत् कथं न विरुध्यते तत्र विरोधः स्यात्। अत्र विषये नागेशभट्टः तत्र कथयति ननु ज्ञापकात् सुबन्तस्य प्रकृतित्वे प्रातिपदिकात् परः सुबन्तात् परः इत्यर्थः अत्र स्यात्। तत् सुबन्तात् परत्वम् अव्यवहितत्वं प्रातिपदिकात् व्यवहितत्वं सामर्थ्यात् इति प्रातिपदिकस्यापि सन्निहितत्वात् तद्विशेषणं वृद्धात् इत्यादि भविष्यति को विरोधः इति प्रश्नः अत्र नागेशभट्टेन उपस्थापितः। उच्यते यदि अलुगविधानेन समर्थस्य इति कैकेटपङ्क्तिः वर्तते इति विषये तत्र समाधानम् अग्रे तावत् वृद्धादि विशेषणत्वेन तत्र वृद्धादिविषये वृद्धा वृद्ध स्वरवर्ण द्वजलक्षणे इति विषये अत्र कथयति। तर्हि वृद्धादिविषये वृद्धाच्छ इति सूत्रेण वृद्धात् इति सूत्रेण प्रकृतेः बोधकं भवति अर्थात् अत्र प्रातिपदिकस्य प्रातिपदिकरूपायाः प्रकृतेः ग्रहणं भवति तस्य यतोहि तत्र वृद्धात् इति अत्र प्रातिपदिकस्य विशेषणं वर्तते तो तस्य प्रातिपदिकविशेषणं तस्य प्रकृतित्वं लभ्यते इति प्रकृतित्वप्रतिपादनरूपं यत् प्रयोजनं तदधिकारस्य उक्तं तद्विरुध्यते इत्यर्थः। अर्थात् प्रातिपदिकाधिकारं वर्तते तद्विशेषणतापि तत्र वृद्धात् इत्यस्य सम्पद्यते। कथम् अत्र तथा यत् सप्तम तत्र सुबन्तात् तदेतोत्पत्ति इति सिद्धान्तः भवता अत्र उपस्थापितः। किञ्च विनिगमनाविरहात् उभयोः विशेषणं स्यात् अर्थात् प्रातिपदिकस्यापि विशेषणं पदस्यापि विशेषणं ततस्य ज्ञानामयं शीयः इत्यत्रैव स्यात्। ज्ञानामयं शीयः अर्थात् तत्र वृद्धादित्या इत्यस्य उभय विशेषणत्वे वृद्धात् प्रातिपदिकात् वृद्धाच्च सुबन्तात् इत्यपि अर्थः भवति। गयोरित्यस्य सुबन्तस्य वृद्धत्वाभावात् तत्र छ प्रत्ययः न स्यात् इत्यर्थः। अत्र ज्ञानामयम् इत्यत्र ज्ञेयः इति कथं स्यात् ज्ञानामयं ज्ञेयः अत्र ज्ञेयः इति प्रयोगः कथं स्यात् इत्यत्र विचारः। ज्ञयोरयम् इत्यत्र न स्यात् ज्ञाशब्दः अत्र आवन्तः इति भावः। एवं रूपेण अत्र विचारः कृतः नागेशभट्टेनापि। अग्रे तावत् एतस्य विषये अत्र विचार्यते। समर्थस्य यद् वृद्धं ज्ञाप्रातिपदिकम् इत्येतद्विज्ञायते। समर्थस्य यद् वृद्धं वर्तते ज्ञाप्रातिपदिकं समर्थस्य यद् वृद्धं ज्ञाप्रातिपदिकं तस्य अस्मात् प्रत्ययः इति एव रूपम्। तो समर्थः भवति सुबन्तः सुबन्तशब्दः तस्य समर्थस्य यद् वृद्धं यन्तम् आवन्तं प्रातिपदिकं वा इत्येवेतत् विज्ञायते। तो समर्थस्य अर्थात् विभक्त्यन्तस्य प्रकृतिप्रत्ययत्वेन आश्रितस्य अवयवभूत तत्र स्वरूपं यद् वर्तते प्रकृतेः तस्याः प्रकृतेः अवयवभूतं यद् ज्ञन्तम् तत्र ज्ञन्तम् आवन्तं प्रातिपदिकं स्वरूपं वृद्धादि चेत् भवति ततः समर्थादे प्रत्ययः भवति। एवं रूपेण अत्र एतस्य विचारः अत्र कृतः वर्तते। अत्र पुनः अपि विचारः भवति यद्देवं यदेतद् ज्ञाप्यते कथं
द्विपद आगतं द्विपाद्रूप्यं पृष्ठौह आगतं पृष्ठवाड्रूप्यं कीलालप आगतं कीलालपारूप्यं पपुष आगतं पपिवद्रूप्यम् एतेषां सिद्धि कथं स्यात्? उच्यते पदभावः ऊठ आकार लोभः प्रसरणम् इत्येते विधेयः प्राप्नुवन्ति। अत्र पदभावः यद्द्विपाद इत्यत्र पदभावः प्राप्नुयात्। पृष्ठौ यात् पृष्ठवाड् रूप्यम् इत्यत्र ऊठागमः तत्र पृष्ठौ रूप्यम् इति रूपं स्यात्। कीलालपो इत्यत्र आकार लोपः स्यात्। कीलालपारूप्यम् इति प्रयोगः न भवेत्। एवं अत्र एवं प्रसारणम् इत्येते विधयः प्राप्नोति। संप्रसारणम् अत्र स्यात्। पपुषा आगतं पपिवद् रूपं पपिवत् अत्र वकारस्य संप्रसारणं स्यात्। तो एवं एते अत्र दोषाः उपस्थापिताः। तत्रोच्यते लुकि कृते न भविष्यति। यतो हि अत्र लुक् भवति, लुकः सत्त्वात् अत्र एतानि कार्याणि न स्युः। इतर्हि सामसु साधु सामान्यः विमनस्य साधु वैमन्यः अत्र लोपः प्राप्तिः इति न लोपः प्राप्नुयात्। उच्यते लुकि कृते भत्वात् न भविष्यति। यदा लुक् स्यात् तर्हि भसंज्ञा सत्त्वात् तत्र लोपः स्यात्। अत्र पुनः प्रश्नः भवति, इदं हि सम्प्रदायं लुक्रियतां न लोपयति। पूर्वं लुक् भवति न लोपो वा भवति, किमत्र कर्तव्यम्? उच्यते परत्वान् न लोपः। एवं तर्हि इदमपि सम्प्रदायं न लोपः क्रियतां तथितोत्पत्तिरिति किमत्र कर्तव्यम्? उच्यते परत्वात् न लोपः करणीयः, पश्चात् तथितोत्पत्तिः करणीया। तदा उच्यते असिद्धः न लोपः, तस्य असिद्धत्वात् तथितोत्पत्तिरत्र भविष्यति। उच्यते परिगणितेषु कार्येषु न लोपः असिद्धः, अर्थात् सर्वत्र लोपस्य सिद्धः न भवति। तत्र सूत्रं वर्तते, लोपः तत्र सर्वत्र न भवति। यत्र विषय यतो हि न लोप विषय तावत् तथा प्रयोगः अत्र विहितः वर्तते, तथा तत्रैव न लोपः तत्र असिद्धः भवति। सर्वत्र न लोपस्य असिद्धता नैव जायते इति तथा विचारितं वर्तते। तर्हि प्रश्नः भवति, यत् कुत्र न भवति तत् न लोपः सुस्रसंज्ञा तुक् विधिषु कृति। एतद् विषयो न लोपस्य तत्र प्रतिपादितं तथा वर्तते। सर्वत्र न एवं नास्ति, यत् सर्वत्र तथा भवति। अतः यत्र न लोप विषये यथा चिन्तनं वर्तते, यत्र न लोपः कुत्र असिद्धः न भवति, एतद् विषये प्रतिपादितं। किं प्रतिपादितं? तत्रैव विचार्यते, यत् न लोपस्य असिद्धिः कुत्र भवति कुत्र न भवति। तदा उच्यते न लोपः सुविधौ स्वरविधौ संज्ञाविधौ कृतिटिग्विधौ। तत्र यः न लोपः सः असिद्धः न भवति, अन्यत्र असिद्धः भवति। तो अत्र किमस्ति? अत्र किमस्ति? सुविधि अत्र वर्तते। अतः सुविधे अत्र सत्त्वात् अत्र लोपः तत्र असिद्धः न भवति। परत्वा न लोपः सिद्धो न लोपः तस्य सिद्धात् तथोपत्ति भविष्यति। परिगणितेषु कार्येषु लोपः सिद्धः न चेदं तत्र परिगण्यते, अतः अत्र तु असिद्धिः भविष्यति। इदमपि तत्र परिगण्यते। कथं? सुविधि सर्वविभक्त्यन्तः समासः। अत्र सुपो विधि सुविधि, सुबन्ताद् विधि सुविधि, सुप् विधि सुविधि सर्वविभक्त्यन्तः, अतः सुविधित्वेन एतेषां ग्रहणं भवति। एवं रूपेण अत्र एतस्य समाधानं जातम्। अग्रे तावत् सूत्रं वर्तते तत्र जातः इति सूत्रविषये अत्र भाष्यकारः व्याख्याति। अणादयः घादयश्च प्रत्ययाः प्रकृताः तेषाम् अतः प्रभृत्यर्थाः समर्थविभक्तयश्च निर्दिश्यन्ते। प्रत्यय के अणादयः प्रत्यय तत्र घादयः घकौ राष्ट्रावारपारात् घकौ इति घ ख इत्यादि प्रत्ययाः कथिताः वर्तन्ते, ते प्रकृताः वर्तन्ते।
तेषाम् अतः प्रभृति अर्थात् तत्र जात इत्यस्मात् सूत्रात् अतः अनन्तरम् अन्यानि सूत्राणि सन्ति। तैश्च सूत्रैः अत्र प्रभृत्यर्थः तेषाम् अतः प्रभृत्यर्थः समर्थ विभक्तयश्च निर्दिश्यन्ते। अर्थात् तत्र अर्थोपि समर्थ विभक्तयश्च अर्थात् सप्तम्यन्तात् प्रातिपदिकात् अत्र भवति एवं तो तत्रेति सप्तमी समर्था जाता इत्यस्मिन् अर्थे यथा विहितं प्रत्यय अर्थात् येन शब्देन यः प्रत्ययः वहितः स जातादिषु अर्थेषु भवति इत्यर्थः। यथा सुग्ने जाता सुग्नः, मथुरायां जातः मथुरः, उत्से जातः औत्सः, एवं उदपाने जातः औदपानः, राष्ट्रे जातः राष्ट्रीय, वारपारे जातः वारपारिणः, शकले जातः शाकलिका, मकले जातः माकलिका, ग्रामे जातः ग्राम्यः ग्रामीणः, एवं कत्रे जातः कात्रेयः। एवं रूपेण अत्र विचारः जायते। एवं रूपेण तत्र ग्रामीणः इति भवति, कात्रेयः औम्बेयः, एते सर्वेपि प्रयोगाः अत्र दर्शिताः वर्तन्ते। जातादिषु अर्थेषु अनादयः प्रत्ययाः सन्ति पूर्वकथिताः ते प्रत्ययाः भवन्ति। अत्र विषये विचारयति भाष्यकारः किमर्थं जातादयः अर्थाः निर्दिश्यन्ते। ते जातादयः कथं निष्पद्यन्ते। उच्यते जातादिषु अर्थेषु घादयो यथा स्युः स्वार्थे मा भूः चेत् अर्थनिर्देशः स्यात् स्वार्थे प्रत्ययासु। उच्यते नैतदस्ति प्रयोजनं शेष इत्यनुवर्तते न स्वार्थे न भविष्यन्ति। यतो हि शेषे इति निर्देशः वर्तते तर्हि स्वार्थे तु तेषां विधानं कथम् अनुभवितुमर्हति। यतो हि शेषेषु अर्थेषु तत्र एते प्रत्ययाः भवितुमर्हन्ति। उत्तरेणापि शेषाधिकारं चतुर्थपर्यन्तादपत्यार्थकृत्या स्वार्थे घादिषु प्राप्तेषु शेषाधिकारः स्वार्थे व्यतिरिक्तार्थपरिग्रहार्थः वर्तते। तेन तेषु अर्थेषु उच्यते नैतदस्ति प्रयोजनं शेषनिवृत्तेन स्वार्थे न भविष्यन्ति। अतः कथम् अत्र पाठः पुनरावृत्ति स प्रश्नः समागतः। तथा अतः उत्तरं पठति तत्र जातादिषु वचनं नियमः अर्थात् तत्र शेषाधिकारे ये प्रत्ययाः कथिताः सन्ति ते सप्तम्यन्तात् जाते अर्थे एव भवन्तु। यदि नियमः क्रियते दार्शदाः सक्तवः औलूखलः यावकाः तेषां प्रयोगाणां सिद्धिः कथं स्यात्। दृश्यति पृष्टाः दार्शदाः उल्लूखेन हताः इति औलूखलः एवं एतेषां शब्दानां तस्मिन् तस्मिन् अर्थे कथं सिद्धिः स्यात्। एवं संस्कृतम् इत्येवं भविष्यति। तेन संस्कृतम् अर्थात् तत्र संस्कारः भवति। दृशदा दृशदेन पृष्टः दार्शदा दृष्टेन तस्मिन् तस्य संस्कारः तथा भवति। अतः संस्कृतार्थेन एतेषां समेषाम् अर्थानां ग्रहणमत्र भवितुमर्हति। संस्कृतमित्यं भविष्यति। भवेत् सिद्धं दार्शदा सत्त्वा इदं तु न सिद्ध्यति औलूखलः यावकः। संस्कृते नाम तद्भवति यत् एतत् अपकृष्य तो अत्र एवं कल्पते यत् अत्र संस्कृतमित्यं भविष्यति। भवेत् सिद्धं दार्शदा इदं तु न सिद्ध्यति औलूखलः यावकः इत्यस्य सिद्धिः कथं। संस्कृतं तद्भवति यत् तत एव अकृष्य अभ्यवह्रियते। ततः अवकृष्य यस्य तत्र व्यवहारे ग्रहणं भवति तदेव तत्र संस्कारः तथा संस्कृतम् उच्यते। न च यावकः उलूखलादेव अपकृष्य अभ्यवह्रियन्ते। अवश्यं रन्धनादीनि प्रतीक्षाणि भवन्ति तथैव तेषां तत्र प्रयोगो न भवति। तस्मान्नार्थः अनेन नियमेन अतः अयं नियमः न प्रवर्तते। कस्मान्न भवति तत्र आस्ते तत्र शेते अत्र भवत्येव तादृशः स्वरूपम् उच्यते। अत्र एतस्मिन् विषये उच्यते भवति भवतः कथनम् उच्यतं तत्र शोभनं वर्तते। किन्तु अत्र एवमस्ति यत् तेषां तत्र
उल्लूखला यावका उल्लूखलादेव अवकृष्यन् तेषां तत्र तथा व्यवहारः न भवति, भक्षणं न भवति। रन्धनादिकार्यं विधा एव तेषां भक्षणं कर्तुं शक्यते। तदवश्यं रन्धनादीनि प्रतीक्षाणि, तस्मान्नार्थ अनेन निमित्तस्य तस्मिन् आवश्यकता भवति। कस्मान्न भवति? तत्रास्ते तत्र शेते इति भवति, उच्यते अनविधानात्। तच्च अवश्यम अनविधानम आश्रयितव्यम्। तत्र अग्रे एवं करणीयम्। तच्च अवश्यम अनविधानम आश्रयणीयम्। तत्र अस्ते शेते इत्यत्र विषये एतेषाम् अनविधानं भवति। तच्च अवश्यम अनविधानं क्रियमाणेष्वपि अर्थनिदेषु यत्र जातादिषु उत्पद्यमानेन प्रत्ययेन अर्थस्य अविधानं न भवति। न भवति तत्र प्रत्योत्पत्ति नहीं विजायते। येषां एवं अग्रे तावत् विचारः भवति। तच्च अवश्यम अनुधान आश्रयेण क्रियमाणेष्वपि हि अर्थनिर्देशेषु यत्र जातिषु उत्पद्यमानेन प्रत्ययेन अर्थस्य विधानो न भवति, न भवति तत्र प्रत्योत्पत्ति। अर्थात तदै प्रत्योत्पत्ति यथा जातिषु अर्थेव एव तेषां विधानं स्यात्। अतः अतएव संस्कृतम् इत्यनेन अत्र तत्र पृष्ठादिकस्य अर्थस्य सर्वस्य ग्रहणात् तत्र कश्चन भवति। यथा अङ्गुल्याखनति वृक्षमूलात् तत्र आगता एतानि एतं भूताः प्रयोगाः न भवन्ति, अतः तत्र प्रत्योत्पत्तिरपि न जायते। न तर्हि इदानीं जातयर्थाः निर्देष्टव्याः। अस्यावस्थायां तत्र जातयर्थोऽपि न निर्देष्टव्याः। उच्यते निर्देष्टव्याः। किं प्रयोजनम्? अपवादविधानार्थम्। अपवादस्य विधानार्थं जैसे यथा प्राविशष्ठप्, अत्र प्राविश जाता प्राविशिका इति जाते। अत्र क्वमभूत्? प्रविशि भवाः प्रावृषेण्या तत्र उच्यते यत् प्राविशवा प्राविशेण्याः बलाकाः। अत्र अवादवादनार्थम् एतस्य प्रयोजनं वर्तते। प्राविश जाता प्राविशिकः क्वमभूत्? प्राविशि भवाः प्राविशेण्याः बलाकाः अत्र न स्यात्। यानि तु एतानि निरपवादानि अर्थादेशनानि तानि शक्यानि अकर्तुम्। तत्र यानि एतानि निरपवादान्यर्थादेशनानि तानि अकर्तुं शक्यानि, तेषां न करणीयम्। कृतलब्धकृतकुशलाः इति सर्वगुणाः देवदत्ता, अत्र तस्य पाठस्य आवश्यकता नास्ति इत्यर्थः। अतएव अग्रे तादृशः तत्र व्याख्यानविशेषः सञ्जातः। अग्रे तावत् सूत्रं वर्तते स्रविष्ठा फल्गुन्यनुराधा स्वातिथिश्य पुनरवसु हस्तविशाखाषाढ बहुला लुक्, एतत् सूत्रं वर्तते। एतत् सूत्रस्य विषये काशिकाकारः तावत् वदति यत् सर्विष्ठादिभ्यः शब्देभ्यः नक्षत्रेभ्यः आगतस्य जातार्थे लुक् भवति। अर्थात् आगतस्य अर्थस्य जातार्थे लुक् भवति। यत् तस्मिन् स्त्री प्रत्ययस्यापि लुक् तद्धित् इति लुक् भवति। यथा सर्विष्ठा जाता स्रविष्ठः, एवमेव फाल्गुन्यां जाता फल्गुना, अनुराधायां जाता अनुराधा, स्वात्यां जाता स्वाति, तिष्यः पुनर्वसु, हस्तः विशाल च आषाढ। एवं रूपेण अत्र एते शब्दाः अत्र दत्ताः सन्ति। अग्रे तावत् काशिकाकारः वदति लुक् प्रकरणे चित्रा रेवती रोहिणीभ्यः स्त्रियाम् उपसंख्यानं। लुक् प्रकरणे चित्रा शब्दस्य रेवती शब्दस्य रोहिणी शब्दस्यापि ग्रहणमत्र करणीयं। तेन चित्रायां जाता चित्रा, रेवत्यां जाता रेवती, रोहिण्यां जाता रोहिणी। स्त्री प्रत्ययस्य लुक् कृते गौरित्वात् ङीष्, अर्थात् अत्र लुक् प्रकरणे तत्र न केवलं स्रविष्ठादीनाम् अपितु चित्रा रेवती रोहिणी तिष्याणां एतासां समेषाम् अत्र ग्रहणं
प्रमाणिकतया भवति। अग्रे तावत् अत्र उच्यते लुक् प्रकरणे चित्रा रेवती एतेषां तथा चित्रायां जातः चित्रा रेवती रेवत्यां जातः रेवती रोहिणी स्त्री प्रत्ययस्य लुक् कृते गौरत्वादित्वात् अत्र ङीष भवति तेन रे चित्रा रेवती इत्यादि प्रयुज्यते। फल्गुन्यषाढाभ्यां टानौ वक्तव्यं। फल्गुनी शब्दात् आषाढः शब्दात् अत्र टानौ वक्तव्यं। टानौ नाम अर्थात् टकारान् ङीप् अत्र वक्तव्यं। नकारः अत्र स्वरार्थं करणीयम् अतः ट इति न इति वक्तव्यं तेन अत्र नित्याद्रि नित्यम् इत्यस्य इत्यनेन तत्र आद्युदात्तः स्यात्। एवं तत्र टकारत्वात् तत्र ङीप् स्यात् तदर्थम् अत्र वर्तते। सर्विष्ठाषाढाभ्यां क्षण विभक्तम् अतः सर्विष्ठा शब्दात् आषाढः शब्दात् अत्र क्षण प्रत्ययः भवति तेन आविष्ठीयः आषाढीयः इति रूपं भवति। एवम् एतत् सूत्रस्य व्याख्यानं काशिकाग्रन्थे वर्तते। भाष्यकारः अत्र किं विचारयति? भाष्यकारः लुक् प्रकरणे चित्रा रेवती विरोहिणीभ्यः स्त्रियाम् उत्सङ्ख्यान इति वार्तिकमत्र उपस्थापयति। सः कथयति लुक् प्रकरणे चित्रा रेवती रोहिणीभ्यः स्त्रियाम् उत्सङ्ख्यानं कर्तव्यं। चित्रायां जाता चित्रा अत्र लुक् भवति। स्त्री चित्रा रेवती रेवती स्त्री रेवती एवं रोहिणी स्त्री रोहिती अत्रापि तथैव वर्तते। फल्गुन्यषाढाभ्यां टानौ इति वार्तिकम् अर्थात् फल्गुनी यः शब्दः वर्तते एवं तत्र आषाढः यः शब्दः वर्तते तत्र टकारग्रहणं नकारग्रहणमपि करणीयं तेन अत्र नित्यादिदत्तस्य टकारात् अत्र ङीप् स्यात्। तो फल्गुनी आषाढः उपदधाति। स्रविष्ठाषाढाभ्यां क्षण स्रविष्ठा शब्दात् आषाढः शब्दात् क्षण प्रत्ययस्य विधानं भवति तेन स्रविष्ठायां भवः श्राविष्ठीयाः आषाढायां भवः आश्रीयाः। एवं रूपेण अत्र विचारः। अग्रे तावत् उच्यते नवा नक्षत्रेभ्यो बहुलं लुक् वचनात्। नवा वक्तव्यः एतस्य कथनस्य आवश्यकता नहीं। कथं किं कारणं? नक्षत्रेभ्यो बहुलं लुक् वचनात्। नक्षत्रेभ्यो बहुलं लुक् भवति अतः बाहुलुकात् लुक् प्रसंगात् अत्र कश्चन दोषः न जायते। तो एवं एतस्य सूत्रस्यापि व्याख्यानम् अत्र सम्पद्यते। अत्रैव विरम्यतेऽपि। सर्वेभ्यो नमः। जयतु।